ॐ नमो भगवते वासुदेवाय श्रीमन्नारायणीयं दशकं पतिमून् हिरण्याक्षपथं श्लोकम् आरु मुदल् पतु वरे ततशूलं कालप्रदिमृषिदैत्ये विसृजति त्वयि चिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टोमुष्ट्या सघलु विदुदं स्त्वां समतनोद् गळन् माया त्वयि किल जगन्मोहन भवच्चक्रज्योतिष्कनलवनिपादेन विधुदे ततो मायाचक्रे पितनरोषान्धमनसं गरिष्ठाभिमुष्टिप्रहृदिभिरभिग्नन्दमसुरं स्वपादाङ्गुष्टेन श्रवणपदमूदे निरवधि महाकायः सोऽयं तव चरणपादप्रमधितो गणद्वक्त्रो वक्त्रात् अपददृशिभिषाखि तदा त्वामुद्धामा प्रमदभरविद्योधिहृदया मुनीन्द्रा सान्द्राभिस्तुलिभिरनुवन् अध्वरदनु तुषिच्छन्दो रोमस्वभिपुशघनश्चक्षुषी घृतं चतुर्होदारो ङ्रौ वदने चोदर इधा ग्रहजिह्वायां ते परपुरुषकर्णे च चमसा विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदा मुनीन्द्रैरित्यादिस्तवनमुगलैर्मोदिदमना महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् सुदृष्णं सम्प्राप्त सुगरसविहारी मधुरिपो निरुन्ध्यारोघं मे सकलमपि वातालयपते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द